सर्वे आगताः किम्? आं गुरुर्यः वयं सर्वेऽपि आगताः। सम्यक् शिष्यः अद्य अनध्ययनमस्ति, भवतां पाठः नास्ति। सत्यं वा? आं सत्यं, परन्तु अन्यदेकं कार्यं सूचयामि। किं तद् गुरुवर्यः? वदामि, सावधानं शृण्वन्तु। पार्श्वस्थे ग्रामे अद्य रथोत्सवः प्रचलति। भवन्तः सर्वे तत्र गत्वा रथोत्सवं दृष्ट्वा सायङ्काले प्रत्यागच्छन्तु। अहो भाग्यः, महान् सन्तोषः। वयं सर्वे इदानीमेव गच्छामः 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 गच्छामः। परन्तु बहु जागरूकतया गन्तव्यं, यतः अहं भवतां बुद्धिमतां जानामि। वयं बहु जागरूकाः भवामः गुरुवर्यः। भवतु सर्वे मिलित्वा एव गच्छन्तु। तथैव अस्तु गुरुवर्यः। तथापि एतेषां मन्दमतीनां विषये इतोपि मम विश्वासः नास्ति। अतः एवं करोमि, सर्वे पङ्क्तिशः तिष्ठन्तु। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। पश्यन्तु, भवन्तः 10 जनाः सन्ति। मध्ये मध्ये परिशीलयन्तु, सर्वे आगताः वा, कोऽपि चितः वा इति। अवश्यं परिशीलयामः गुरुवर्यः। वयं गच्छामः। शुभं भवतु। शुभं भवतु। आगच्छन्तु, नो चेत् विलम्बः भवति। आगताः भोः, आगताः। वयं सर्वेपि स्मः किल? वयं सर्वे स्मः। परन्तु मित्राणि, वयम् एकं नदीं तीर्त्वा अग्रे आगतवन्तः। तत्र सर्वेपि तीर्त्वा आगताः वा इति मम संशयः। ममापि समेव संशयः। अतः एव गुरुहूतवान् अस्ति। मध्ये मध्ये सर्वे सन्ति वा इति परिशीलयन्तु इति। सत्यं वा? सत्यं। जनाः अपि भवामः इति इदानीमेव परिशीलयामः। मित्राणि, भवन्तः सर्वे पङ्क्तिरूपेण तिष्ठन्तु। अहं गणयामि। 1 2 3 4 5 6 7 8 9। सत्यं खलु? दशमः कुत्र गतः? भोः, भवान् गणनां सम्यक् न जानाति। आगच्छन्तु, अहं गणयामि। 1 2 3 4 5 6 7 8 9। सत्यमेव खलु? 9 जनाः एव सन्ति। तर्हि दशमः कः? सः कुत्र गतः? अत्र एव स्यात्। एतेषु एव स्यात्। एतेषु दशमः कः? भोः, कः कोलाहलः?
भोः पश्यतु अहमेव गणितं दर्शयामि एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव पश्यतु नवजनाः एव स्मः दशमः कुत्र गतः मित्रा भवान् एव दशमः यः दशमस्य अन्वेषणं करोति एवं वा मित्राणि एषः एव लोकस्य व्यवहारः एवमेव वयम् आत्मनः अन्वेषणं कुर्वन्तः भवामः विषयः देहः इन्द्रियाणि प्राणाः मनः बुद्धिः अहङ्कारः चित्तम् अज्ञानम् इत्येतेषु अन्यतमः एव आत्मा स्यात् इति चिन्तयन्तः वयं तत्र एव तस्य अन्वेषणं कुर्मः परन्तु वयं न जानीमः यत् यः अन्वेषणं करोति सः एव आत्मा सः एव परब्रह्म. ಮಿತ್ರರೇ, ಇದೇ ಲೋಕದ ವ್ಯವಹಾರ. ಹೀಗೆ ನಾವು ಆತ್ಮದ ಅನ್ವೇಷಣೆಯನ್ನು ಮಾಡುತ್ತಿರುತ್ತೇವೆ. ವಿಷಯಗಳು ದೇಹ, ಇಂದ್ರಿಯಗಳು, ಪ್ರಾಣ, ಮನಸ್ಸು, ಬುದ್ಧಿ, ಅಹಂಕಾರ, ಚಿತ್ತ, ಅಜ್ಞಾನ ಹೀಗೆ ಯೋಚಿಸುತ್ತಾ ಇದರಂತೆಯೇ ಆತ್ಮ ಎಂದು ಭಾವಿಸಿ ಅದನ್ನೇ ಚಿಂತಿಸುತ್ತೇವೆ. ಆದರೆ ಯಾರು ಹುಡುಕುತ್ತಿರುತ್ತಾನೋ ಅವನೇ ಆತ್ಮ ಎಂದು ತಿಳಿಯುವುದಿಲ್ಲ. ಆತನೇ ಪರಬ್ರಹ್ಮ ಎಂಬ ಕಿರುನಾಟಕ ಮಾಡಿದ ಎಲ್ಲ ಮಕ್ಕಳಿಗೂ ಧನ್ಯವಾದಗಳು. ಈಗ ನಮ್ಮ ಮಕ್ಕಳುಗಳು ಅವ್ರ ಪರಿಚಯನ ಅವರೇನೆ ಸಂಸ್ಕೃತದಲ್ಲಿ ಮಾಡ್ಕೋತಾರೆ. ಮಮ ನಾಮ ಪರ್ಣಿಕಾ. मम नाम आर्यन रघुनंदनः. मम नाम भवन तेजप्रसादः. मम नाम मन्वितः. मम नाम रविकुमार. मम नाम निशांत तेजप्रसादः. मम नाम निहालः. मम नाम दीवितः. मम नाम मन्वितः. मम नाम तस्मै. ನಮ್ಮ ನಾಮ ಅವ್ಯನಃ. ಮಮ ನಾಮ ದ ಬಾಬು ವಿಲೋಕಃ. ದ ಬಾಬು